नमते विश्व साधनम् ओम देवस्य गृहे गृहे देवस्य गृहे गृहे मनयो गृहे गृहे मनयः वसन्ति मनयो वसन्ति देवानां वसन्ति देवानां कवयः देवानां कवयः पार्थिवासः कवयः पार्थिवासः पार्थिवासः देवा इदं देवा इदं मे सुमनस्यमानो मे सुमनस्यमानो दिवि शतमानं भविष्यति पुरुषेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति सत्मन्त्रार्थ सत्यासन्तु वेदोक्तं परिपूर्ण आचन्द्रार्थं वंशाभिवृद्धिरस्ताय Good. Nice. God bless you. Battery recharge time flash key Yes, sir. శ్రీరాజ్ అక్షంత వేసేవా అదిగో శ్రీనివాస్ అక్కడ ఏనా రాంపండి కిరణ్ అక్షంతలు అటు వెళ్ళవయ్యా